जन्तुवो जलदश्यामाः शार्ङ्गज्याघातकर्कशाः त्रैलोक्यनगरस्तम्भाः चत्वारो हरिबाहवः। काव्यप्रकाशस्य काव्यलक्षणं विचारितं तत्र तद्दोषौ शब्दार्थौ इत्यादि वाक्ये अनलंकृति इति पदं शब्दार्थयोः विशेषणत्वेन प्रयुक्तम्। अनलंकृति इति पदे नय ईषदर्थे वर्तते। तत्र ईषत्वम् अस्फुटत्वे पर्यवस्यति। तेन अर्थः जातः क्वचन अस्फुटालंकारो अपि शब्दार्थो काव्यम् इति। अलंकारस्य अस्फुटत्वे बीजं वर्तते, कारणं वर्तते कवि तात्पर्या विषयत्वम्। मुख्य रूपेण अस्फुटत्वस्य बीजम् एतदेव स्वीकरणीयम्। क्वचित् क्वचित् व्याख्यातं वर्तते यत् अलंकारस्य बोधकः शब्दः यत्र साक्षात् प्रयुक्तः न भवति तत्र अलंकारस्य अस्फुटत्वं भवति। एवं अस्फुटालंकारो अपि शब्दार्थो काव्यम्। तर्हि कुत्र क्वापि यत्र रसः स्फुटः वर्तते रसाभिव्यञ्जने एव यत्र कवेः तात्पर्यं भवति। एतादृशं स्थलं किम् अस्ति इति काव्यप्रकाशे उदाह्रियते। यथा इति पद्यं प्रसिद्धं वर्तते यः कौमारहरः स एव हि वरः ता एव चैत्रक्षपाः ते चोन्मीलितमालतीसुरभयः प्रौढाः कदम्बानिलाः सा चैवास्मि तथापि तत्र सुरतप व्यापारलीलाविधौ रीवारोधसि वेतसी तरुतले चेतः समुत्कण्ठते। अत्र अनेकानि अवान्तरवाक्यानि सन्ति। अस्य पद्यस्य प्रसङ्गः द्विधा व्याख्यातः वर्तते। तत्र प्रथमा व्याख्या अस्ति यत् काचन स्वाधीनपतिका नायिका वर्तते यस्याः प्रेम्णा आकृष्टः पतिः तदधीनः भवति। सा नायिका स्वाधीनपतिका स्वाधीनभर्तृका वा उच्यते। सा स्वाधीनपतिका नायिका अत्र सूचयति यत् केचन वरादयः ये पदार्थाः सन्ति, ये रमणीयाः पदार्थाः सन्ति, ते उपभोक्ताः अपि नवीनतां व्रजन्ति। ते रमणीयाः भवन्ति। क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः इति प्रतिपादितम्। स्वाधीनपतिका नायिका अत्र वदति यत् ये मम वरादयः पदार्थाः वरादीनि यानि उपकरणानि सन्ति मया असकृत उपभुक्तानि, तथापि
तानि पुनः पुनः उत्कंठां जनयन्ति। एतानि वरादीनि उपकरणानि अत्यन्तम् उपादेयानि सन्ति, रमणीयानि सन्ति इति व्यञ्जनावृत्त्या अत्र प्रतिपाद्यते। इदं पद्यं शिलाभट्टारिकायाः कवयित्र्याः विद्यते इति टीकाकाराः वदन्ति। शार्ङ्गधरपद्धतौ एतत् स्पष्टम् अस्ति। अस्य अर्थः वर्तते, स्वाधीनपतिका नायिका वदति, यः कौमारहरः कौमारस्य मम कन्यात्वस्य यः वर्तते हरः, यः आसीत्, यः नायकः मम कौमारं कुमारस्य भावं कौमारं हृतवान्, कन्यावस्थायामपि संभोगेच्छायाः उत्पादनं कृत्वा मम कन्यात्वं यः अपहृतवान् नायकः स एव वरः वर्तते। अत्र स इत्यनेन वरस्य पूर्वम् उपभुक्तत्वं सूच्यते। अस्मिन् पद्ये तच्छब्दः अनेकधा प्रयुक्तः वर्तते। तच्छब्देन तेषु तेषु पदार्थेषु उपभुक्तता प्रतिपाद्यते। यः वरः अस्ति स मया पूर्वम् उपभुक्तः वर्तते। मम कौमारं कन्यात्वं यः पाणिपीडनेन, विवाहकरणेन अथवा कामकलायाः ज्ञापनेन, संभोगेच्छायाः उत्पादनेन हृतवान् स एव अत्र प्रसिद्धः वरः प्रियः वर्तते। ब्रीयते, स्वेच्छया स्वीक्रियते इति स वरः प्रेम्णा स एव श्रेष्ठः वरः अस्ति। एवं अनेन वाक्येन आलम्बन विभावः सूचितः। नायिकायां रतेः उद्बोधस्य कारणम् अत्र वर्तते। नायकः, यः नायकः पूर्वम् उपभुक्तः वर्तते, अतः वरः एव अत्र आलम्बन विभावः अस्ति। अग्रे उद्दीपन विभावाः उच्यन्ते। अत्र एव पदं यत् अस्ति तत् प्रसिद्धार्थकत्वेन अपि वर्णितं। स एव प्रसिद्धः वरः वर्तते इति। पुनश्च ताः एव चैत्रक्षपाः, चैत्रस्य ताः एव क्षपाः रात्रयः सन्ति, यासु रात्रिषु मया स कौमारहरः वरः उपभुक्तः। अतः कालरूपः यः वर्तते उद्दीपन विभावः सोऽपि उपभुक्त एव वर्तते। चैत्ररात्रि प्रभृतयः पदार्थाः रमणीयाः भवन्ति, अतः उपभुक्ताः अपि ते रतिं जनयन्ति, रतये उत्कंठां प्रतिपादयन्ति, सूचयन्ति।
पुनश्च पवनरूपः उद्दीपनविभावः अत्र सूच्यते। ते च उन्मीलितमालतीसुरभयः प्रौढाः कदम्बानिलाः। ते एव कदम्बानिलाः सन्ति। कदम्बस्य कदम्बसम्बन्धिनः अनिलाः येषु अनिलेषु येषु वातेषु कदम्बपुष्पस्य सौरभम् अस्ति, अतः सुरभयः सौरभवन्तः ते एव अनिलाः सन्ति। कदम्बपुष्पस्य वर्षासु सद्भावेन चैत्रक्षपाभिः सह अत्र समन्वयः न संगच्छते। अतः टीकाकाराः वदन्ति कदम्बशब्देन अत्र धूलिकदम्बाख्यः कश्चन पुष्पविशेषः ग्राह्यः। एवं तेषामेव कदम्बानां धूलिकदम्बानाम् अनिलाः धूलिकदम्बसम्बन्धिनः अर्थात् धूलिकदम्बनिष्ठ सौरभवन्तः अनिलाः ते एव सन्ति। एते पुनः कीदृशाः सन्ति? तो उन्मीलित मालती सुरभयः। उन्मीलिता विकसिता या वर्तते मालती वासंतिकलता, तया उन्मीलितया मालत्या अथवा उन्मीलिताभिः मालतीभिः वासंतिकलताभिः एते अनिलाः सुरभयः सन्ति, सौरभवन्तः सन्ति। पुनश्च एते प्रौढाः सन्ति। प्रौढत्वं किं वर्तते अनिलेषु? मान विच्छेदपटुत्वम्। एतादृशाः अनिलाः सन्ति यत्र काचिदपि नायिका मानं कर्तुं न प्रभवति। स्वपतिं प्रति प्रियं प्रति सा रुष्टा भवितुं नार्हति। यदि मानं करिष्यति तर्हि तस्य मानस्य भङ्गः एभिः अनिलैः अवश्यमेव विधास्यते। अतः मानच्छेदे मानविनाशे पटुत्वं यत् वर्तते अनिलेषु स तदेव अत्र प्रौढत्वं वर्तते। अर्थात् मानविच्छेद निपुणाः कदम्बानिलाः ते एव अत्र सन्ति। एवं अनिलरूपाः एवं च चैत्ररात्रिरूपाः उद्दीपनविभावाः अत्र सूचिताः। अत्रापि ते इत्यनेन ताः इत्यनेन च चैत्रक्षपाणाम् एवं च तादृशानाम् अनिलानाम् उपभुक्तत्वम् एव सूच्यते। एते सर्वे नवीनाः न सन्ति अद्य, ते तु उपभुक्ताः एव विराजन्ते। पुनः अग्रे सा वदति सा च एवास्मि, अहम् अपि सा एव अस्मि। अत्र अस्मि इति पदम् अहमर्थकं वर्तते। तिङन्तप्रतिरूपकम् अव्ययम् अस्ति। अस्मि शब्दस्य अर्थः अहम् इति। यथा अग्रेपि काव्यप्रकाशस्य श्लोके प्रयोगः अस्ति, अत्रास्मि करोमि सख्यः। अस्मि करोमि, अहं करोमि। अतः अस्मि अहमपि सा एव, अर्थात् अहमपि नवीना नास्मि। अहमपि नायकेन उपभोक्ता अस्मि, अथवा अहमपि सा एव अस्मि यया नायकादयः पदार्थाः
पूर्वम् उपभुक्ताः एवं सत्यपि तथापि चेतः मम मनः समुत्कण्ठते। मम मनः उत्कण्ठितम् अत्र भवति। चेतः समुत्कण्ठते, तत्र उत्कण्ठायाः विषयः कः वर्तते? तर्हि उत्कण्ठा विषयः यत्र प्रतिपाद्यते सुरतव्यापारलीलाविधौ। सुरत व्यापारलीला विधि विषयकः यः उत्कण्ठारूपः व्यभिचारी भावः स मयि जन्यते। एवं सुरतरूपं संभोगरूपः यः व्यापारः वर्तते तत्र व्यापारे कुट्टमितादयः याः लीलाः व्यापाराः भवन्ति तत्र विधौ तत्करणे चेतः समुत्कण्ठते। सुरतक्रियायाः दीर्घतायाः सुरतव्यापारस्य अर्थात् सुरतक्रियायाः दैर्घ्यस्य दीर्घतायाः संपादकानि यानि कुट्टमितादि कर्माणि सन्ति, हावभावादीनि सन्ति, तत्र चेतः समुत्कण्ठते। कुत्र? तर्हि उच्यते रीवारोधसी। रीवायाः नद्याः रोधसी तटे, तत्रापि वेतसी तरुः यः वर्तते, वेतसीनां तरूणां तले चेतः समुत्कण्ठते। अत्रापि तत्र इति पदं प्रयुक्तं, तेन तत्र सुरतव्यापारलीलाविधौ तत्र रेवारोधसी तत्र वेतसी तरुतले इति तत्र पदं सर्वत्र योजनीयं। तेन सुरतव्यापारलीलाविधिः अपि नवीनः नास्ति। रेवारोधः अपि तदेव वर्तते यत् पूर्वं भुक्तम् अस्ति। वेतसी तरुतलम् अपि तदेव वर्तते यदपि उपभुक्तम्। एवं उत्कण्ठायाः किमपि कारणम् अत्र नास्ति, औत्सुक्यस्य कारणं नास्ति, तथापि मम चेतः सम्यक् रूपेण उत्कण्ठते। तत्रैव सुरतव्यापारलीलाविधौ तत्रैव रेवारोधसी तत्रैव वेतसी तरुतले च मम मनः उत्कण्ठायुक्तं भवति। अथवा समुत् इति पृथगपि पदं कर्तुं शक्यते। समुत् मुदा युक्तं मम चेतः हर्षेण युक्तं मम चेतः कण्ठते उत्कण्ठितं भवति। एतदपि व्याख्यानं कर्तुं शक्यते। एवं अत्र नायकरूपः विभावः अस्ति। एवं च चैत्रक्षपा कदम्बानिल रेवारोधः वेतसी तरुतल रूपाः अत्र उद्दीपन विभावाः सन्ति। एवं एतादृक् कथनं रतेः एव कार्यं भवति। अतः नायिकया प्रयुज्यमानानि एतानि वाक्यानि एव रतेः अनुभावाः सन्ति। रतेः कार्यभूतत्वात् एते अनुभावाः सन्ति। प्रसिद्धं वर्तते यत् लोके रतेः यत् भवति, रतेः उद्बोधस्य यत् कारणं भवति तदेव आलम्बन विभावः उच्यते। सोपि विभावः आलम्बन विभावः उद्दीपन विभावः। किन्तु यदा रतिः समुत्पद्यते
तदा रतेः कानिचन कार्याणि भवन्ति, यथा रोमाञ्चादीनि, कटाक्षादीनि, प्रेमपूर्णानि वचनानि च। त एवं वचनरूपः अत्र वर्तते अनुभावः। एवं च उत्कण्ठारूपः औत्सुक्यरूपः अत्र व्यभिचारी भावः प्रतीयते। पुनश्च अत्र समुत इति व्याख्यायते, तर्हि हर्षरूपः अत्र हर्षरूपः अपि व्यभिचारी भावः वर्तते। एवं अत्र नायकरूपालम्बन विभावेन चैत्रक्षपादिरूपेण उद्दीपन विभावेन एतादृक् प्रयोगरूपेण एतादृक् वाक्यप्रयोगरूपेण अनुभावेन एवं च उत्कण्ठादिना व्यभिचारिणा नायिकायाः रतेः अभिव्यञ्जने एव कवेः तात्पर्यं वर्तते। कवेः तात्पर्यविषयी भूता अत्र रतिः अस्ति, अर्थात् श्रृंगाररसः अस्ति। एवं अत्र श्रृंगाररसः साधारण्येन आस्वाद्यमाना या भवति रतिः, सा श्रृंगाररसः उच्यते। रसाभिव्यञ्जनम् एव कवेः मुख्य तात्पर्यं वर्तते। अतः रसस्य अत्र प्रधानता अस्ति। पुनश्च अन्यत् व्याख्यानं भवति यत् या एषा वक्त्री नायिका वर्तते सा काचन असती अस्ति। अतः प्रतिवेशिनी न जानीयात् यत् एषा अद्य कुत्र केन च सह समागमाय गृहात् गच्छति। अतः प्रतिवेशिनीं वञ्चयितुम् एषा वदति। वस्तुतः तस्याः अन्यः कश्चन नायकः वर्तते, किन्तु प्रतिवेशिनीं वञ्चयितुम् एषा कथयति यत् वरः मम स एव वर्तते, वरः अन्यः नास्ति इति वदति। तेन प्रतिवेशिनी जानीयात् यत् एषा स्वकीयेनैव पूर्वोपभुक्तेन वरेण सह मेलितुं गच्छति। एतादृशं यदि व्याख्यानं क्रियते तर्हि नायकान्तरविषया नायिकानिष्ठा रतिः अत्र प्रतीयते। तदा श्रृंगारस्य अत्र आभासता भवति, तर्हि श्रृंगाररसाभासः स्वीकरणीयः। एतत् वर्तते टीकाकाराणां मतान्तरम्। अन्यत् मतम् एतत् अस्ति। अस्तु, किन्तु अत्र सिद्धान्तदृष्ट्या विचारणीयम्। अत्र वदति मम्मटः अत्र कश्चिदपि अलङ्कारः स्फुटः नास्ति। एषा या काव्यप्रकाशस्य पंक्तिः अस्ति, एतद् यद् वाक्यं वर्तते तद्विरोधेन अन्ये बहवः प्रतिपादयन्ति। यथा साहित्यदर्पणकारेण प्रतिपादितं यत् अत्र विभावनालङ्कारस्य विशेषोक्तेः अलङ्कारस्य च यः संकरः वर्तते, सन्देहसंकरः, स सन्देहसंकरालङ्कारः अत्र स्फुटः वर्तते। अतः मम्मटेन इह न कश्चित् स्फुटः अलङ्कारः इति यदुक्तं तत् समीचीनं नास्ति इति साहित्यदर्पणकृता उक्तम्। किन्तु
एतत् खण्डने अनेके टीकाकाराः प्रवृत्ताः। ते वदन्ति यत् अत्र शङ्करः यः अलङ्कारः वर्तते स स्वयमेव अस्फुटः वर्तते। संदेहविषयः यः भवति स तु अस्फुटः एव भवति। तर्हि इदम् अत्र द्रष्टव्यं कथम् अत्र विभावना भवति, कथं च अत्र विशेषोक्तेः संभावना अत्र वर्तते। उत्कण्ठा तदेव वस्तु प्रति भवति। प्रायेण यद् वस्तु पूर्वम् उपभुक्तं दृष्टं स्पृष्टं वा न भवति, नवीनत्वं यस्मिन् भवति तत्र उत्कण्ठा भवति इति प्रायेण दृश्यते। अत्र तु वरादयः यावन्तः पदार्थाः सन्ति तेषु उपभुक्तत्वं वर्तते, अनुपभुक्तत्वं नास्ति। अनुपभुक्तत्वं नाम नवीनत्वम्। एवं अनुपभुक्तत्वरूपस्य नवीनत्वस्य कारणस्य अभावेपि अत्र उत्कण्ठारूपं कार्यं जन्यते। अनुपभुक्तत्वरूपस्य कारणस्य अभावेपि उत्कण्ठारूपस्य कार्यस्य यत्र वर्णनम् अस्ति, अतः अत्र कारणाभावेपि कार्योत्पत्तिरूपा विभावना अत्र अस्ति। अतः इह विभावनालङ्कारः वर्तते। अथवा एवमपि वक्तुं शक्यते यत् अत्र अनुत्कण्ठायाः उत्कण्ठाविरोधिनः उत्कण्ठायाः अभावस्य अत्र कारणम् उपभुक्तत्वम् अस्ति। किन्तु उपभुक्तत्वरूपे कारणे सत्यपि उत्कण्ठाभावः यत्र न जन्यते, अनुत्कण्ठा न जन्यते, अपितु उत्कण्ठा एव जन्यते। इत्थम् उत्कण्ठाभावस्य कारणस्य उपभुक्तत्वस्य सत्त्वेपि उत्कण्ठाभावरूपस्य कार्यस्य अनुत्पत्त्या अत्र विशेषोक्तिः अलङ्कारः भवति। अतः कारणसत्त्वेपि कार्याभावः कार्यानुत्पत्तेः वर्णनम् उच्यते विशेषोक्तिः। अत्र किमपि कारणं तु भवत्येव, यद्वशात् कारणाभावेपि कार्यं भवति अथवा कारणसत्त्वेपि कार्यं न भवति। किन्तु तथा वर्णनं विधीयते येन अत्र विरोधः प्रतीयते। कारणाभावेपि कथं कार्यं जातम् अथवा कारणसत्त्वेपि कार्यं कथं जातम्, एतादृक् केवलं वर्णनं क्रियते येन विरोधाभासः वस्तुतः मूलरूपेण एतादृशेषु अलङ्कारेषु तिष्ठति। तो विरोधमूलकाः एते अलङ्काराः भवन्ति। इत्थं विश्वनाथेन विभावना विशेषोक्त्योः अलङ्कारयोः सन्देहसङ्करस्य स्फुटत्वं प्रतिपादितम्। किन्तु शङ्कर संदेह पदमेव तत्र अस्य अलङ्कारस्य अस्फुटत्वं द्योतयति। किंच कवेः अत्र तात्पर्यम् एव नास्ति, यतोहि कवेः तात्पर्यविषयः अत्र वर्तते रसः। अतः अत्र
विभावना विशेषोक्त्योः स्फुटत्वम् अथवा तत्संकरस्य स्फुटत्वं न संभवति इति वदन्ति। किन्तु कुत्रचित् लिखितं यत् अत्र विभावनायां कारणाभावस्य वाचकं पदं यदि भवति अथवा विशेषोक्तौ कार्याभावस्य बोधकं किञ्चित् पदं प्रयुक्तं भवति तदैव तत्र विभावनाया विशेषोक्तेश्च स्फुटत्वं संभवति। अत्र तु वाचकं पदं तथा किमपि नास्ति, अस्मात् कारणात् तयोः अस्फुटत्वं वर्तते। एतदपि वक्तुं शक्यते, किन्तु मुख्यं कारणं वर्तते कवितात्पर्यविषयत्वाभावः। यद्यपि अत्र तथापि शब्दस्तु प्रयुक्तः, एवं च तथापि शब्देन अत्र कथञ्चिदपि कारणाभावः कार्याभावश्च धर्तुं शक्यते। अतः वाचकत्वाभावेन अस्फुटत्वं वर्तते विभावना विशेषोक्त्योः इति वक्तुं न शक्यते। अतः अस्फुटत्वस्य कारणं तात्पर्याविषयत्वम् एव स्वीकरणीयम्। एवं यः कौमारहरः स एव हि वरः, अत्र हरः वरः इत्यत्र रेफानुप्रासः वर्तते। अत्र रेफानुप्रासः स्फुटतया प्रतीयते। अन्त्यानुप्रासः पदान्त्यानुप्रासः हरः वरः इत्यत्र अस्ति। एवं च मीलितमालति इत्यत्र अपि अनुप्रासस्तु अस्ति, किन्तु अनुप्रासः यः वर्तते स शृङ्गाररसस्य प्रकाशकः नास्ति, यतो हि ध्वनिकृता उक्तं शृङ्गारादौ नानुप्रासः प्रकाशकः इति। अनुप्रासस्य सद्भावेपि अत्र रसस्य उपकारः न भवति। तस्मात् कारणात् अत्र अनुप्रासस्य अस्फुटत्वं वर्तते इति अनेके टीकाकाराः प्रतिपादयन्ति। किन्तु येषाम् एतदपि वचनं विचारणीयं भवति। यदि अनुप्रासः शृङ्गाररसं न प्रकाशयेत् तदा स्वयमेव काव्यप्रकाशकृता अलङ्कारप्रकरणे अनुप्रासस्य रसानुकूलत्वं तत्र प्रतिपादितम्। एवं च अपसारय घनसारं दूरे कुरुहारम् अलमलमालिमृणालैः इत्यादि पद्यम् उदाहृतं। तत्र तु उक्तं यत् अत्र अनुप्रासः वाचकमुखेन अर्थात् शब्दद्वारा रसम् उपकरोति। स्वयमेव ग्रन्थकारः तत्र रेफानुप्रासस्य रसोपकारकत्वं तत्र प्रतिपादयति। किन्तु अत्र टीकाकाराः ध्वनिसिद्धान्तम् अनुसृत्य वदन्ति अनुप्रासः प्रकाशकः तस्य न भवति इति। अतः मूलग्रन्थात् अत्र विरोधः सम्पद्यते। अतः रेफाद्यनुप्रासस्य शृङ्गाराप्रकाशकत्वेन अस्फुटतायाः प्रतिपादनं संगतं नास्ति, समुचितं नास्ति। अतः अत्र अनुप्रासस्य अस्फुटतायां कारणं तदेव ग्राह्यं यदत्र कवेः अनुप्रासनिबन्धने तात्पर्यं नास्ति, संरम्भः अत्र नास्ति। यथा अन्यत्र स्वच्छन्दोच्छलदच्छ इत्यादौ वर्तते। अतः कवितात्पर्यविषयत्वाभावेन अत्र
अनुप्रासस्य अपि अस्फुटता प्रतिपादनीया एवं च अत्र न कश्चित् स्फुटोऽलङ्कारः इति मूलग्रन्थः संगच्छते। एवं केचन वदन्ति यत् अस्मि इति अस्त्यर्थकं पदं वर्तते, तर्हि अस्ति अस्ति इति क्रियायाः सर्वत्र योगः भवेत्। यः कौमारहरः स एव वरः अस्ति, एवं ताः एव चैत्रक्षपाः सन्ति, अनिलाः एव ते एव सन्ति। अतः अत्र असधातुवाच्यायाः क्रियायाः प्रस्तुतेषु सर्वेषु समन्वयात् अत्र तुल्ययोगिता अलङ्कारः वर्तते इति। तुल्ययोगितालङ्कारः अत्र स्फुटः वर्तते। तुल्ययोगिता तत्र भवति यत्र द्वयोः प्रस्तुतयोः अथवा अनेकेषां प्रस्तुतानाम् एकेन क्रियारूपेण धर्मेण अथवा अन्येन गुणरूपेण धर्मेण सम्बन्धः भवति, तत्र तुल्ययोगिता भवति। यथा सायंकालः वर्तते, एवं च भवने काचित् नायिका भ्रमति, तस्याः मुखं रमणीयं वर्तते, पुनश्च आकाशे चन्द्रः प्रकाशते। तदानीं यदि केनचित् उच्यते मुखं चन्द्रश्च प्रकाशते इति, तदा मुखम् अपि प्रस्तुतं वर्तते, चन्द्रः अपि प्रस्तुतः अस्ति। द्वयोः प्रस्तुतयोः अत्र प्रकाशनक्रियया सम्बन्धः अस्ति। अतः एतादृशे स्थले तुल्ययोगितालङ्कारः स्वीक्रियते। तथैव अत्र असधातुबोध्या क्रिया या वर्तते, तस्याः सम्बन्धः वरादिभिः सर्वैः प्रस्तुतैः पदार्थैः अस्ति। अतः तुल्ययोगितालङ्कारः वर्तते, स स्फुटः वर्तते इत्यपि वक्तुं न शक्यते। यतोहि अस्मि इति अहमर्थकम् अव्ययं वर्तते, किंच अस्मि इत्यस्य पुरुषपरिणामः कर्तव्यः भवति। यः कौमारहरः स एव वरः अस्ति इति प्रथमपुरुषे विपरिणामः, एवं च चैत्रक्षपाः सन्ति इत्यत्र प्रथमपुरुषे बहुवचने विपरिणामः क्रियते। एवं विपरिणामकरणम् एव तत्र तुल्ययोगितालङ्कारस्य अस्फुटत्वम् अत्र ज्ञापयति। अतः तुल्ययोगितालङ्कारः अपि अत्र स्फुटः नास्ति, किंच तत्र एकया क्रियया एव सम्बन्धेन तत्र तुल्ययोगितालङ्कारः न भवति। वस्तुतः कविसम्प्रदायः वर्तते यत् ययोः पदार्थयोः सादृश्यं लोके प्रसिद्धम्, उपमानोपमेयभावः ययोः पदार्थयोः भवति, तयोः एव एकया क्रियया एकेन धर्मेण यदा सम्बन्धः भवति तदैव तुल्ययोगिता तत्र भवति। मुखस्य चन्द्रस्य च उपमानोपमेयभावः प्रसिद्धः वर्तते, अतः मुखं चन्द्रश्च प्रकाशते इति कथनेन तत्र तुल्ययोगिता भवति। तुल्ययोगितालङ्कारे उपमालङ्कारः तत्र व्यङ्ग्यरूपेण प्रतीयते। अत्र तु वरस्य चैत्रक्षपादिभिः सह सादृश्यं नास्ति, अतः सादृश्याभावात् एकक्रियायाः सम्बन्धे सत्यपि अत्र तुल्ययोगितायाः
अलङ्कारत्वं स्वीकर्तुं न शक्यते। एवं टीकाकारैः अस्मिन् पद्ये अन्येपि समुच्चयादयः अपि अलङ्काराः, विविधा अलङ्काराः तत्र प्रदर्शिताः सन्ति। पुनश्च तेषाम् अलङ्काराणाम् अस्फुटत्वं प्रतिपादितम् अस्ति। अस्तु, एवं जातं यत् अत्र रसनिबन्धने एव कवेः तात्पर्यम्, अतः रसः वर्तते यत्र स्फुटः। एवं च अलङ्काराः काकतालीयन्यायेन स्वयम् आगताः अपि सन्ति, तर्हि भवन्तु नाम तत्र कविसंरम्भगोचरत्वं नास्ति, कवितात्पर्यविषयत्वं नास्ति। अतः अत्र कस्यचिदपि अलङ्कारस्य स्फुटत्वं नास्ति। अत्र रसः एव मुख्यतात्पर्यविषयः वर्तते। पुनः अग्रे मम्मटेन उच्यते रसस्य प्राधान्यात् नालङ्कारता। कश्चित् ब्रूयात् यत् अत्र रसः यः वर्तते स एव अलङ्कारः अस्ति, यतो हि दण्डिप्रभृतयः उद्भटप्रभृतयः ये आलङ्कारिकाः सन्ति ते रसं शब्दार्थयोः शोभाकारित्वेन शोभातिशायित्वेन वा अलङ्कारत्वं स्वीकुर्वन्ति। अतः अत्र रसः यः वर्तते स तु अलङ्कारः स्फुटः वर्तते। रसरूपस्य अलङ्कारस्य स्फुटत्वेन कथं मम्मटेन उक्तं यत् अत्र कश्चिदपि अलङ्कारः स्फुटः नास्ति इति भवति संशयः। तस्यैव संशयस्य निराकरणाय उक्तं मम्मटेन रसस्य प्राधान्यात् अलङ्कारता नास्ति। अत्र रसस्य प्रधानता वर्तते। प्राधान्यं नाम किं? विश्रान्तिधामत्वं। सहृदयस्य चेतः वा यत्र विश्राम्यति एतावता अलम् इति। अलम भावः यत्र जायते पर्याप्तम् एतद् जातं तत्रैव प्रधानता स्वीक्रियते। एतादृशे श्लोके अलङ्कारे विभावनादौ कवेः चित्तं न विश्राम्यति अपितु रसे एव विश्राम्यति। रसस्य विश्रान्तिधामता अस्ति। अतः रसः यत्र वर्तते प्रधानं, न तु शब्दार्थौ। रसेन उपस्कृतौ शब्दार्थौ यो स्तः तत्र शब्दार्थयोः सहृदयस्य चेतः न विश्राम्यति अपितु अभिव्यज्यमाने मुख्यतात्पर्यविषयीभूते रसे एव अत्र सहृदयचित्तस्य विश्रान्तिः भवति। अतः रसस्य अत्र वर्तते प्रधानता। प्रधानं यद् भवति तत् अलङ्कारः न भवति। दण्डिप्रभृतिभिः रसस्य प्रधानतायामपि अलङ्कारत्वं स्वीकृतं। रसवद्दर्शितस्पष्ट शृङ्गारादिरसोदयम् इत्यादिना प्रतिपादितम् अस्ति। किन्तु काव्यप्रकाशकारः ध्वनिसिद्धान्तप्रतिष्ठापकः वर्तते, ध्वनिसिद्धान्तम् अनुसरति। अतः आनन्दवर्धनेन ध्वन्यालोकस्य द्वितीये उद्योते रसवदादीनाम् अलङ्काराणां रसध्वनेश्च यः विषयविभागः प्रदर्शितः तमेव अनुसरन् मम्मटेन उच्यते अत्र यत्र रसस्य प्राधान्यात् नालङ्कारता। यत्र तु रसः अन्यस्य रसस्य अथवा अन्यस्य वाक्यार्थस्य
अंगभूतः भवति तत्रैव रसस्य रसपदादीनां वा अलङ्कारता स्वीकृता। ध्वनिकारेण उक्तम् अस्ति प्रधानेऽन्यत्र वाक्यार्थे यत्राङ्गं तु रसादयः काव्ये तस्मिन्नलङ्कारो रसादीरिति नेमतिः। अन्यस्मिन् वाक्यार्थे प्रधाने सति यत्र प्रधानं वाक्यार्थं प्रति प्रधानं रसं प्रति रसादीनाम् अंगता भवति तत्रैव रसादीनाम् अलङ्कारता स्वीकर्तुं शक्यते। किन्तु यत्र रसः प्रधानभूतः स तु ध्वनिरूपः काव्यात्मरूपः अस्ति, अतः तस्य अलङ्कारता स्वीकर्तुं न शक्यते। यथा अयं स रसनोत्कर्षी इत्यादौ श्रृंगारस्य करुणं प्रति अंगता प्रतिपादिता, अतः श्रृंगारस्य तत्र अलङ्कारता वर्तते, करुणस्य प्राधान्यं तत्र अस्ति। किन्तु अत्र श्रृंगारातिरिक्तः कश्चन अर्थः प्राधान्येन न प्रतीयते, अतः अत्र रसस्य प्रधानता वर्तते। अतएव उक्तं रसस्य प्राधान्यात् नालंकारता इति। एवं काव्यप्रकाशस्य प्रथमोल्लासे अनुबन्धचतुष्टयं प्रतिपादितं। तत्र काव्यं यत् वर्तते तस्य प्रयोजनम् उक्तम्, एवं च काव्यस्य स्वरूपम् उक्तम्। एतेन सूचितं यत् काव्यप्रकाशस्य विषयः वर्तते काव्यं विषयः अस्ति। काव्यस्य यत् प्रयोजनं वर्तते तदेव प्रयोजनम् अस्य ग्रन्थस्य भवितुम् अर्हति, यतो हि काव्यं प्रति अयं ग्रन्थः ज्ञापकत्वेन बोधकत्वेन अंगं वर्तते। एवं मंगलाचरणं काव्यप्रयोजनं काव्यकारणं काव्यस्वरूपं च एतावद्यावत् प्रतिपादितम्। तत्र तददोषो शब्दार्थो इति वाक्यं केषाञ्चित् मते काव्यस्य स्वरूपं वर्तते, लक्षणं वर्तते, अन्येषां मते तु लोकोत्तरवर्णानिपुणकविकर्मकाव्यम् एतदेव लक्षणं वर्तते। तत्र दोषाभावादिकं वर्णनायां लोकोत्तरतायाः आधायकं भवति। शब्दार्थरूपं यत् काव्यं वर्तते तयोः शब्दार्थयोः रसाभिव्यञ्जकत्वम् आनन्दजनकत्वं वा तदैव आगच्छति यदा तत्र दोषाभावः स्यात्। एवं च तत्र गुणयोगः स्यात्, गुणाभिव्यञ्जकत्वं भवेत्। एवं च अलङ्कारयोगः स्यात्। क्वचित् भवतु नाम अस्फुटालङ्कारयोगः, किन्तु अलङ्कारयोगस्तु भवेत् एव। एवं दोषाभावेन अलङ्कारयोगेन गुणयोगेन च शब्दार्थयुगलं रसाभिव्यञ्जकं भवति, काव्यपदेन व्यपदेश्यं च भवति इति तात्पर्यं वर्णितम्। एवं काव्यस्वरूपं विचारितम्। अग्रे मम्मटेन काव्यस्य त्रयः भेदाः प्रतिपादिताः सन्ति।